मम प्रियाः देशवासिनः नमस्कारः। अद्य तावत् पञ्चविंशत्युत्तर-द्विसहस्रतमवर्षस्य प्रथमः मन की बात कार्यक्रमः प्रवर्तमानः अस्ति। भवन्तः सर्वे अवश्यम् एतस्मिन् विषये अवधानं कृतवन्तः स्युः यत् प्रतिक्रमं मन की बात कार्यक्रमः मासस्य अन्तिमे रविवासरे भवति, परम् एतस्मिन् क्रमे वयम् एक सप्ताह पूर्वम् एव अर्थात मासस्य चतुर्थ रविवासरस्य स्थाने तृतीये रविवासरे एव मिलन्तः स्मः। यतः आगामि सप्ताहान्ते रविवासरे एव गणतन्त्रदिवसः अस्ति। अहं सर्वेभ्यः अपि देशवासिभ्यः गणतन्त्रदिवसस्य अग्रिमशुभकामनाः प्रयच्छामि। सखायः, ऐषमः गणतन्त्रदिवसः अतिविशिष्टः अस्ति। एषा हि भारतीय गणतन्त्रस्य 75तमी वर्षपूर्ति अस्ति। एतस्मिन् वर्षे संविधान प्रवर्तनस्य 75 वर्षाणि पूर्णानि जायन्ते। संविधान सभायाः तान् सर्वान् अपि महतः व्यक्तित्वसम्बलितान् अहं नौमि, यैः आस्माकीनं पवित्र संविधानम् अस्मभ्यं प्रदत्तमासीत्। संविधान सभायाः अवधौ अनेकेषु विषयेषु सुदीर्घाः चर्चाः जाताः। ताः चर्चाः संविधान सभायाः सदस्यानां विचाराः, तेषां वाणी अस्मदीयं विशिष्टं रिक्थम् अस्ति। अद्य मन की बात कार्यक्रमे मम प्रयासः अस्ति अहं कतिपयानां महतां नेतॄणां मूलस्वरं तत्र भवतः सर्वान् श्रावयेयम्। सखायः, यदा संविधान सभया स्वकार्यम् आरब्धमासीत् तदा बाबा साहब आम्बेडकर वर्येण परस्पर सहयोग विषये एकः महत्वपूर्णः विषयः उपस्थापितः आसीत्। तदीयम् एतत् सम्बोधनम् आङ्ग्लभाषायामस्ति। अहं ततः एकम् अंशम् अत्र भवतः श्रावयामि। यावत् अन्तिमलक्ष्यस्य प्रश्नः अस्ति, अहं चिन्तयामि यत् अस्मासु एतस्मिन् विषये कापि शङ्का न स्यात्, कीदृशः अपि सन्देहः न भवेत्। परं मम भयं यदर्थमस्ति तदहं स्पष्टरूपेण अत्र व्यक्तं करोमि। यथाहम् उक्तवान्, अस्माकं काठिन्यं समस्या वा भविष्यविषयिणी नास्ति। अस्माकं काठिन्यम् एतत् यत् विविधतापूर्ण एषः यः जनसमूहः अस्माकम् अस्ति, कथं स समूहः एकमतेन निर्णयं कर्तुं प्रेरितः स्यात्, अथ तन्मार्गे सहयोगपुरस्सरम् अग्रे नयेत्, यः मार्गः अस्मान् ऐक्यभावार्थम् अग्रेसरान् कुर्यात्। अस्माकं काठिन्यं परमलक्ष्यसम्बद्धं नापि अपितु प्रारम्भसम्बद्धमस्ति। सखायः, बाबा साहब वर्यः अत्र सबलं वदनासीत् यत् संविधान सभा संघटिता सती मतैक्यं सम्पाद्य परस्परं मिलित्वा सर्वहिताय कार्यं कुर्यात्। अहं भवतः संविधान सभायाः अपरमेकं ध्वन्यङ्कनांशं श्रावयामि। एषः ध्वनिः डॉक्टर राजेन्द्र प्रसाद वर्यस्य अस्ति, यः अस्माकं संविधान सभायाः प्रमुखः आसीत्। आयान्तु डॉक्टर राजेन्द्र प्रसाद वर्यं शृणुमः। अस्माकम् इतिहासः सूचयति, अथ अस्माकं संस्कृतिः शिक्षयति यद्वयं शान्तिप्रियाः स्मः आस्म च। आस्माकीनं साम्राज्यं साफल्यं च भिन्नप्रकारकमस्ति। वयम् अन्यान् कदापि मेखलाभिः न बद्धवन्तः। भवतूनां ताः मेखलाः लौहनिर्मिता स्वर्णनिर्मिताः वा। वयं तु अन्यजनान् लौहधातोः अपि सुदृढेन सुन्दरेण सुखप्रदात्रा च चीनाङ्कुशेन आत्मना बद्धवन्तः। तच्च बन्धनं धर्मस्य अस्ति, संस्कृतेः अस्ति, ज्ञानस्य च अस्ति। वयमधुना अपि तम् एव मार्गम् अनुसरामः। अथ अस्माकीना एका एव इच्छा अस्ति, अभिलाषः अस्ति यद्वयम् एतस्मिन् संसारे सुखशान्तिप्रवर्तनाय सहायकाः भवेम। अथ संसाराय सत्याहिंसयोः तादृशम् अस्त्रं प्रयच्छेम याभ्याम् अधुना वयं स्वातन्त्र्यं यावत् प्रापिताः। अस्माकं जीवने संस्कृत्यां च किञ्चित् तथाविधं तत्त्वमस्ति येन विपरीतेऽपि काले सति अस्मभ्यं जीवनशक्तिः कल्पिता।
यदि वयं स्वीयान् आदर्शान् समक्षम् उपस्थापयेम तर्हि वयं संसारस्य महतीं सेवां कर्तुं प्रभवामहे। सखायः राजेन्द्र प्रसाद वर्यः मानवीय मूल्यानि प्रति देशस्य प्रतिबद्धतायाः विषयम् उपस्थापितवान्। अधुनाहं भवतः सर्वान् डॉक्टर श्यामा प्रसाद मुखर्जी वर्यस्य स्वरं श्रावयामि। असौ अवसराणां समानतायाः विषयम् उपस्थापितवान्। डॉक्टर श्यामा प्रसाद मुखर्जी वर्येण उक्तमासीत्, I hope, sir, that we shall go ahead with our work. मम आशास्ति यत् सत्यपि सर्वकाठिन्ये वयं स्वीयं कार्यम् अग्रे सारेम। अथ एतत् प्रकारेण तादृशस्य महतः भारतस्य निर्माणे सहयोगं कुर्याम यत् कस्यापि समुदायविशेषस्य वर्गविशेषस्य वा न स्यात्, अपितु एतस्यां महाभूम्यां निवसतां प्रत्येकं व्यक्तेः, पुरुषस्य, महिलायाः, बालानां च मातृभूमिः एषा स्यात्। भवतु नाम ते केनापि धर्मेण, जाति, समुदायेन वा सम्बद्धाः। सर्वे अपि समानम् अवसरं प्राप्नुयुः, येन स्वीयश्रेष्ठ प्रतिभायाः अनुसारेण ते आत्मानं विकसितं कर्तुं शक्नुयुः, अथ भारतस्य मातृभूमेः सेवां च कुर्युः। सखायः आशासे यत् संविधानसभायाः चर्चावधिकान् एतान् मूलस्वरान् श्रुत्वा भवन्तः आह्लादम् अनुभूतवन्तः स्युः। अस्माभिः देशवासिभिः एतेभ्यः विचारेभ्यः प्रेरणां प्राप्य एतादृशस्य भारतस्य निर्माणार्थं कार्यं करणीयं, यस्मिन् अस्माकं संविधाननिर्मातॄणामपि गर्वानुभूतिः स्यात्। सखायः गणतन्त्रदिवसात् एकदिनपूर्वं जान्युआरि मासस्य 25 दिनाङ्के राष्ट्रियमतदातृदिवसः अस्ति। एषः दिवसः एतदर्थं महत्त्वपूर्णमस्ति यतोहि एतस्मिन् दिवसे भारतीयनिर्वाचनायोगस्य स्थापना अभवत्। अस्माकं संविधाननिर्मातृभिः संविधाने निर्वाचनायोगार्थं लोकतन्त्रे जनानां सहभागितार्थम् अत्यन्तं प्रमुखं स्थानं कल्पितमस्ति। देशे यदा 1950-तमवर्षात् 1952-तमवर्षावधौ प्रथमवारं निर्वाचनं जातं, तदा कतिपयानां जनानां संशयः आसीत्, अपि देशस्य लोकतन्त्रं जीवितं तिष्ठेत्? परमस्माकं लोकतन्त्रेण सर्वाः अपि शङ्काः मिथ्या प्रमाणिता। वस्तुतः भारतभूमिः लोकतन्त्रस्य जननी अस्ति। विगतेषु दशकेषु अपि देशस्य लोकतन्त्रं शक्तं समृद्धं च जातम्। अहं निर्वाचनायोगस्य अपि धन्यवादं करोमि, येन यथावसरम् अस्माकं मतदानप्रक्रिया आधुनिकी, शक्तिमती च कृता। आयोगेन जनशक्तिः इतोपि शक्तिमतीं कर्तुं प्रविधिशक्तेः उपयोगः कृतः। अहं निर्वाचनायोगं निष्पक्षनिर्वाचनायोजनाय तस्य कार्यप्रतिबद्धतायै च वर्धापयामि। अहं देशवासिनः कथयामि, ते अधिकाधिकसंख्यायां स्वमताधिकारस्य उपयोगं कुर्वन्तु, सर्वदा एव कुर्वन्तु, अथ देशस्य लोकतान्त्रिकप्रक्रियायाः भागभूताः सन्तः एतां प्रक्रियां शक्तां कुर्वन्तु इति। मम प्रियाः देशवासिनः, प्रयागराजे महाकुम्भस्य श्रीगणेशः सञ्जातः। चिरस्मरणीयः जनप्लवः, अकल्पनीयं दृश्यं, समरसतायाः च असाधारण संगमः। ऐषमः कुम्भपर्वणि अनेके दिव्ययोगाः अपि वर्तन्ते। कुम्भस्य अयम् उत्सवः विविधतायाम् एकतायाः उत्सवम् आचरति। संगमधरायां सिकतासु सम्पूर्णभारतस्य समग्रविश्वस्य च जनाः एकत्रिताः भवन्ति। सहस्रशः वर्षेभ्यः प्रवर्तमानायाम् एतस्यां परम्परायां नास्ति कश्चन भेदभावः न च जातिवादः। एतस्मिन् उत्सवे भारतस्य पूर्वपश्चिमदक्षिणभागेभ्यः जनाः आयान्ति। निर्धनः धनवान् वा भवतु, कुम्भोत्सवे सर्वे समानाः भवन्ति। सर्वे संगमे पुण्यावगाहनं कुर्वन्ति, मिलित्वा भोजनं कुर्वन्ति, प्रसादं प्राप्नुवन्ति। तदा एव खलु कुम्भः एकताया महाकुम्भः अस्ति। कुम्भस्य आयोजनम् अस्मान् एतदपि बोधयति यत् कथम् अस्माकं परम्पराः समग्र भारतम् एकसूत्रेण बध्नन्ति। उत्तरात् दक्षिणदिशि यावत् मान्यतानाम् अङ्गीकृतिः समाना एव अस्ति।
एकत्र प्रयागराजे, उज्जयिन्यां, नासिके अथ हरिद्वारे कुम्भस्य आयोजनं भवति। तथैव दक्षिणवर्तिनि भूभागे गोदावरी, कृष्णा, नर्मदा, कावेरी नदीनां तटेषु पुष्करम् आचर्यते। एतदपि पर्वद्वयम् अस्माकं पवित्रनदीभिः तत्सम्बद्धाभिः मान्यताभिः सम्पृक्तम् अस्ति। एवं प्रकारेण कुम्भकोणम् इत्यतः तिरुक्कडयूर यावत्, कूडवासल इत्यतः तिरुचेरई यावत् अनेकानि एतादृशानि मन्दिराणि सन्ति येषां परम्पराः कुम्भसम्बद्धाः वर्तन्ते। सखायः ऐषमाः भवन्तः अवलोकितवन्तः स्युः, कुम्भोत्सवे यूनां सहभागिता अत्यन्तं व्यापकरूपेण दृश्यमाना अस्ति। अथेतद् अपि सत्यमस्ति, यदा युवसन्ततिः स्वीयसभ्यतया सह गर्वेण सह युनक्ति तदा तेषाम् आधारः इतोपि दृढतरः जायते, अथ तेषां स्वर्णिमभविष्यमपि सुनिश्चितं भवति। ऐषमः कुम्भोत्सवस्य आङ्किकीयविवरणानि अपि अतिमात्रं दृश्यमानानि वर्तन्ते। कुम्भस्य एषा वैश्विकलोकप्रियता प्रत्येकं भारतीयाय गर्वविषयोऽस्ति। सखायः कतिपयदिनेभ्यः पूर्वम् एव पश्चिमबङ्गालराज्ये गङ्गासागरमेलकस्य अपि भव्यम् आयोजनम् अभवत्। संक्रान्तेः पावनावसरे तस्मिन् मेलके विश्वतः समागताः लक्षशः श्रद्धालवः पुण्यावगाहनं कृतवन्तः। कुम्भ, पुष्करम् अथ गङ्गासागरमेलकं चैतानि अस्माकं पर्वाणि सामाजिकसमरसतायाः, सद्भावस्य, एकतायाः च संवर्धनबोधकानि पर्वाणि वर्तन्ते। एतानि पर्वाणि भारतवासिनः भारतीयपरम्पराभिः सह योजयन्ति। अथ यथा अस्माकं शास्त्राणि संसारे धर्मार्थकाममोक्षाणां महत्तां सूचयन्ति, तथैव अस्माकं पर्वाणि परम्पराः चापि आध्यात्मिकान्, सामाजिकान्, सांस्कृतिकान्, आर्थिकान् च सर्वविधपक्षान् शक्तान् कुर्वन्ति। सखायः एतस्मिन् मासे वयं पौष शुक्ल द्वादश्यां श्रीरामस्य बालस्वरूपस्य प्राणप्रतिष्ठा पर्वणः प्रथमं वार्षिकोत्सवम् आचरितवन्तः। ऐषमः पौष शुक्ल द्वादशी जान्युआरी मासस्य 11 दिनाङ्के आसीत्। एतस्मिन् दिने लक्षशः रामभक्ताः अयोध्यायां बालस्वरूपस्य श्रीरामस्य साक्षात् दर्शनं कृत्वा आशीर्वादं प्राप्तवन्तः। प्राणप्रतिष्ठायाः एषा द्वादशी भारतस्य सांस्कृतिकचेतनायाः पुनः प्रतिष्ठायाः द्वादशी अस्ति। अतएव पौष शुक्ल द्वादश्याः एतद्दिनम् एकप्रकारेण प्रतिष्ठा द्वादशी दिनमपि संवृत्तम्। अस्माभिः विकासपथे सञ्चलद्भिः इत्थं हि स्वीयरिक्थानि संरक्षणीयानि, अथ ततः प्रेरणाः प्राप्य सततम् अग्रे वर्धनीयम्। मम प्रियाः देशवासिनः, 25-द्विसहस्रतमवर्षस्य आरम्भे एव भारतेन अन्तरिक्षक्षेत्रे अनेकाः ऐतिहासिक्यः उपलब्धयः अवाप्ताः। अद्य एतत् विज्ञापयन् अहं गर्वमनुभवामि यद् एकेन भारतीयेन बेङ्गलुरूतः अन्तरिक्षक्षेत्रे समारब्धेन नूतनसंवायेन पिक्सेल् इत्यनेन भारतस्य प्रथमः सैटेलाइट कन्स्टेलेशन् फायरफ्लाई इत्याख्यः नैजोपग्रहः सफलतापूर्वकं प्रक्षिप्तः अस्ति। एषः सैटेलाइट कन्स्टेलेशन् इति उपग्रह तारामण्डलं विश्वस्मिन् सर्वतः हाई रिजोल्यूशन हाइपर स्पेक्ट्रिकल सैटेलाइट कॉन्स्टलेशन इति अस्ति। एषा उपलब्धिः न केवलं भारतम् आधुनिकान्तरिक्ष प्रविधौ अग्रणी अकरोत्, अपि तु आत्मनिर्भर भारतस्य दिशि अपि एषा महनीयं पदक्षेपम् उपास्थापयत्। एषा सफलता अस्माकं नैजान्तरिक्षक्षेत्रे संवर्धमानायाः शक्तेः अथ नवोन्मेषस्य प्रतीकभूता अस्ति। अहम् एतस्यै उपलब्धये पिक्सेल इत्यस्य सदस्यान् अपि च इसरो अथ इनस्पेस इत्येते संस्थे प्रति अपि समग्र देशस्य पक्षतः शुभकामनाः प्रकटयामि। सखायः कतिपयेभ्यः दिनेभ्यः पूर्वम् अस्माकं वैज्ञानिकैः अन्तरिक्षक्षेत्रे एव महती उपलब्धिः अर्जिता। अस्माकं वैज्ञानिकाः उपग्रहाणां स्पेस डॉकिंग प्रक्रियां कारितवन्तः। यदा अन्तरिक्षे द्वयोः अन्तरिक्षयानयोः संयोजनं क्रियते तदा एषा प्रक्रिया स्पेस डॉकिंग इति कथ्यते। एषः प्रविधिः अन्तरिक्षकेन्द्रं यावत् प्रेषणव्यवस्थायै अथ चालकाभियानेभ्यः प्रमुखः भवति। भारतम् एतादृशः चतुर्थः देशः संवृत्त येन एषा सफलता अर्जिता अस्ति।
सखायः अस्माकं वैज्ञानिकाः अन्तरिक्षे पादपोत्पादनार्थम् अथ तेषां जीवनार्थम् अपि प्रयासनिरताः वर्तन्ते। एतदर्थम् इस्रो इति सङ्घटनस्य वैज्ञानिकाः लोबिया इत्यस्य बीजं चितवन्तः। डिसेम्बर मासस्य 30 दिनाङ्के प्रेषितानि एतानि बीजानि अन्तरिक्षे एव अंकुरितानि जातानि। एषः अत्यन्तं प्रेरणादायकः प्रयोगः अस्ति, यः भविष्ये अन्तरिक्षे शाकोत्पादनार्थं मार्गं निर्मास्यति। एतेन सर्वेण ज्ञायते यदस्माकं वैज्ञानिकाः सुदूरस्थं चिन्तनं सन्धार्य कार्यं कुर्वन्ति। सखायः अहम् एकम् इतोपि प्रेरणादायकं पदक्षेपं सूचयितुमिच्छामि। IIT मद्रास इत्यस्य एक्स्टेम् इत्याख्यं केन्द्रम् अन्तरिक्षे निर्मितेः निमित्तं नूतनप्रविधौ कार्यं करोति। एतत् केन्द्रम् अन्तरिक्षे 3D प्रिंटेड बिल्डिंग्स, मेटल फॉर्म्स अथ ऑप्टिकल फाइबर्स इत्येतेषु प्रविधिषु अनुसन्धाननिरतं वर्तते। एतत् केन्द्रं विना जलं कंक्रीट इति निर्माणपदार्थं निर्मातुम् अभूतपूर्वप्रविधीः अपि विकसत् अस्ति। एक्स्टेम् केन्द्रस्य एतत् अनुसन्धानं भारतस्य गगनयानाभियानम् अथ भविष्ये अन्तरिक्षकेन्द्रमपि सुदृढं कुर्यात्। एतेन निर्मितिक्षेत्रे आधुनिकप्रविधिभ्यः अपि मार्गाः उद्घाटिताः भवेयुः। सखायः एताः सर्वाः अपि उपलब्धयः एतस्य प्रमाणभूताः सन्ति यत् भारतस्य वैज्ञानिकाः अथ नवान्वेषकाः भविष्यसमाह्वानानि समाधातुं दूरदृष्टिं सन्धारयन्तः वर्तन्ते। अस्माकं देशः अद्यत्वे अन्तरिक्षप्रविधौ नूतनानि कीर्तिमानानि स्थापयति। अहं भारतस्य वैज्ञानिकान्, नवान्वेषकान् अथ युवोद्यमिनः च समग्रदेशस्य पक्षतः शुभकामनाः प्रयच्छामि। मम प्रियाः देशवासिनः, भवद्भिः बहुवारं मनुष्याणां पशूनां च मध्ये विस्मयास्पद मैत्रीभावस्य चित्राणि दृष्टानि स्युः। एवमेव लालितानां पशूनाम् अनुरागकथाः अपि श्रुताः भवेयुः। पशवः लालिताः स्युः, वन्याः वा मनुष्यैः साकं तेषां सम्बन्धः कदाचित् आश्चर्यान्वितं करोति। पशवः यद्यपि वक्तुं न शक्नुवन्ति, परं तेषां भावाः मनुष्यैः सम्यक् अवगम्यन्ते। पशवोऽपि अनुरागभाषाम् अवगच्छन्ति, अनुपालयन्ति च। भवद्भिः सार्धमहम् असमतः एकमुदाहरणं संविभाजयितुमिच्छामि। असमराज्ये नौगांव नामकं स्थानमस्ति। नौगांवः अस्माकं देशस्य महद्विभूतेः श्रीमतः शङ्करदेवस्य जन्मस्थानमप्यस्ति। एतत् स्थानम् अतीव सुन्दरमस्ति। अत्र गजानामपि विशालावासः वर्तते। क्षेत्रेऽस्मिन् गजसमूहैः सस्यानां विनाशस्य अनेकाः घटनाः दृश्यन्ते स्म, येन कृषकाः व्याकुलाः जायन्ते स्म। निकटवर्तिनां प्रायः 100 ग्रामाणां जनाः अनेन अतीव दुःखिता अवर्तन्त। परं ग्रामजनाः गजानामपि वैवश्यम् अवगच्छन्ति स्म। ते जानन्ति स्म यत् गजाः स्वीयक्षुधां निवारयितुं क्षेत्रेषु आगच्छन्ति। अनेन ग्राम्यजनैः समाधानमन्वेष्टुं विचारितं। ग्रामजनैः हस्तिबन्धुः नामकं दलमेकं सङ्घटितम्। हस्तिबान्धवैः पारस्परिकविचारेण प्रायः 800 प्रहेलमितायाम् अनुर्वरकभूम्याम् अपूर्वैकः प्रयासः आचरितः। तत्र ग्रामजनैः सम्भूय नेपियर प्रजातेः तृणानां रोपणं विहितम्। तृणमिदं हि गजेभ्यः अतीव रोचते। अस्य प्रभावेण गजानां क्षेत्रगमनं न्यूनीजातम्। इदं हि सहस्रशो ग्रामवासिनां कृते महत् सुखकरम् अवर्तत। गजेभ्योऽपि तेषां प्रयासः रुचिकरः अवर्तत। सखायः अस्माकं संस्कृतिः दायश्चास्मान् परिवेशस्थैः पशुपक्षिभिः सह अनुरागं शिक्षयतः। एतदस्माकं सर्वेषां कृते अतीव सुखकरमस्ति यद् विगतमासद्वये अस्माकं देशे नूतनं व्याघ्रसंरक्षणकेन्द्रद्वयं योजितमस्ति। तयोरेकं छत्तीसगढ़े गुरु घासीदास तमोरपिङ्गला इति, अन्यं च मध्यप्रदेशे रातापानी व्याघ्रसंरक्षणकेन्द्रमस्ति। मम प्रियाः देशवासिनः, स्वामी विवेकानन्दवर्येण उक्तमासीत् यत् यस्मिन्नपि जने स्वीयविचारं प्रति दृढानुरागः भवति स एव आत्मनः लक्ष्यं प्राप्तुमर्हति। कमपि विचारं सफलं कर्तुम् अस्माकमनुरागः समर्पणभावश्च प्रमुखौ भवतः।
पूर्ण समर्पणेन उत्साहेनैव च नवाचार सृजन साफल्य भावानां मार्गः अवश्यं प्रशस्तः जायते। कतिपयदिनपूर्वं स्वामी विवेकानन्दस्य जयन्त्यवसरे मया विकसित भारत युवनेत्री संवादे सहभागस्य अवसरः अवाप्तः। अत्राहं देशस्य प्रत्येकं भागात् समागतैः युवमित्रैः सह पूर्णदिवसं यापितवान्। युवजनैरत्र स्टार्टअप इति नवोन्मेष संस्कृत्योः महिलानां यूनां च मूलाधारादिषु विविधक्षेत्रेषु स्वीयाः विचाराः संविभाजिताः। एषः कार्यक्रमः मम कृते अतीव स्मरणीयः सञ्जातः। सखायः कतिपयदिनपूर्वमेव स्टार्टअप इण्डिया इति नवोन्मेषाभियानस्य नववर्षाणि सम्पन्नानि। अस्माकं देशे विगतेषु नववर्षेषु यावन्ति नवोन्मेषजातानि स्थापितानि तेषु अर्धाधिकानि द्वितीय तृतीयेभ्यः वा स्तरीयेभ्यः नगरेभ्यः सन्ति। यदा वयम् एतत् शृणुमः तदा प्रत्येकं भारतीयस्य हृदयम् आह्लादितं जायते। अस्यार्थः अस्ति यदस्माकं नवोन्मेष संस्कृतिः केवलं बृहन्नगरेषु एव सीमिता नास्ति। एतद् ज्ञात्वा भवन्तः विस्मिताः भविष्यन्ति। लघुनगरेषु स्थापितानाम् अर्धाधिकानां नवोन्मेष संस्थानां नेतृत्वम् अस्माकं पुत्रीभिः निभाल्यते। यदा एतत् श्रूयते यद् अम्बाला, हिसार, कांगड़ा, चेंगलपट्टू, बिलासपुर, ग्वालियर, वाशिम सदृशानि नगराणि नवोन्मेष केन्द्रत्वेन उद्भवन्ति तदा मनः आनन्दमग्नं जायते। नागालैंड सदृशे राज्ये गतवर्षे नवोन्मेष संस्थानां पंजीकरणे प्रतिशतं 200 वृद्धिः संजाता। अपशिष्ट प्रबंधन, अनवीकरणीय ऊर्जा, जैव प्रविधि, भंडारणादि क्षेत्रेषु नवोन्मेषजातानां संख्या सर्वाधिका दृश्यते। एतानि पारंपरिक क्षेत्राणि नैव सन्ति, परमस्माकं युवमित्राणि परम्परातीतं विचारं धारयन्ति। अनेनैव ते साफल्यमपि अधिगच्छन्ति। सखायः 10 वर्षपूर्वं यदा कोऽपि नवोन्मेषक्षेत्रे अभ्युत्साहते स्म तदा अनेकविधाः कटाक्षाः श्रूयन्ते स्म। कश्चन पृच्छति स्म यद् एतत् नवोन्मेषजातं किं भवति, अन्यः उपदिशति स्म यद् एतेन किमपि न भविष्यति इति। परमधुना पश्यन्तु एकस्मिन्नेव दशके कियत् महदावर्तं समागतमस्ति। भवन्तः अपि भारते उद्भूयमानानां नूतनावसराणां प्रभूतलाभं गृह्णन्तु। यदि भवन्तः आत्मनि विश्वासं धारयिष्यन्ति तर्हि भवदीयाः स्वप्नाः अपि नूतनोत्कर्षम् अधिगमिष्यन्ति। मम प्रियाः देशवासिनः, सद्भावेन निस्वार्थभावेन च कृतानां कार्याणां चर्चा सुदूरं यावत् अवश्यं प्रसरति। अस्माकं च मन की बात प्रसारणम् अस्य व्यापकमञ्चः वर्तते। अस्माकम् एतादृशे विशालदेशे यदि दूरस्थेषु चापि क्षेत्रेषु कोऽपि विशिष्टकार्यं कुर्वन् भवति, कर्तव्यभावं च सर्वोपरि स्थापयति, तर्हि तस्य प्रयासान् प्रस्तोतुमेतत् श्रेष्ठफलकमस्ति। अरुणाचलप्रदेशे दीपक नाबामवर्येण सेवायाः अपूर्वोदाहरणं स्थापितमस्ति। दीपकवर्यः अत्र जीवनालयमेकं चालयति यत्र मनोरोगिणां, शारीरिकदृशा असमर्थानां, वृद्धानां च सेवोपचर्या क्रियते। अत्र मादकद्रव्यव्यसनपीडितानां जनानामपि परिपालनं भवति। दीपक नाबाम महोदयेन किमपि साहाय्यं विना समाजस्य वञ्चितजनानां, हिंसापीडितपरिवाराणां, निराश्रितानां च सेवार्थम् अभियानम् आरब्धम्। अद्य तस्य सेवाकार्यं संस्थारूपेण स्थापितमस्ति। तस्य संस्था अनेकैः पुरस्कारैः अपि सम्मानिता अस्ति। लक्षद्वीपस्य कवरत्तिद्वीपे परिचारिकारूपेण कार्यं कुर्वत्याः के हिण्डुम्बिवर्यायाः कार्यमपि अतीव प्रेरणाप्रदमस्ति। भवन्तः आश्चर्यान्विताः भविष्यन्ति यदसौ 18 वर्षपूर्वमेव शासकीयसेवातः निवृत्ता जाता, परमद्यापि तेनैव कारुण्यस्नेहभावेन जनसेवायां निरता अस्ति, यथा पूर्वं संलग्ना आसीत्। लक्षद्वीपस्यैव के.जी. मोहम्मदस्य प्रयासाः अपि अद्भुताः वर्तन्ते। तस्य परिश्रमेण मिनिकॉय द्वीपस्य सामुद्रिकं परिस्थितितन्त्रं सुदृढं जायते। असौ पर्यावरणं प्रति जनान् अवगतान् कर्तुं गीतरचनामपि करोति। असौ लक्षद्वीप साहित्यकला अकादमी पक्षतः सर्वोत्तम लोकगीत पुरस्कारमपि प्राप्तवान् अस्ति। के.जी. मोहम्मदः सेवानिवृत्तेः अनन्तरं तत्रत्येन संग्रहालयेन साकं कार्यं कुर्वन् अस्ति। सखायः अन्यमेकं सुवृत्तम्
अंडमान निकोबार द्वीपादप्यस्ति। निकोबार जनपदे अपरिष्कृत नारिकेल तैलाय सद्यः एव GI टैग इति विशेषोत्पाद प्रमाणम् उपपादितमस्ति। अपरिष्कृत नारिकेल तैलस्य कृते GI टैग प्रदानानन्तरम् अन्यः नूतनोपक्रमः आरब्धः। अस्य तैलस्य उत्पादने संलग्नानां महिलानां संयोजनेन स्वयं साहाय्य समूहाः संघट्यन्ते। तेभ्यः विपणन प्रचारादीनां विशेष प्रशिक्षणमपि उपपाद्यते। एतद्धि अस्माकम् आदिवासी समुदायानाम् आर्थिक शक्तिकरण दिशायां महत् सोपानं वर्तते। मम विश्वासः अस्ति यद् अनागते काले निकोबारस्य अपरिष्कृत नारिकेल तैलं विश्वे सुप्रचारितं भवितुमर्हति। अस्मिन् अभियाने अंडमान निकोबारीय महिला स्वयं साहाय्य समूहानां योगदानं सर्वाधिकं भविष्यति। मम प्रियाः देशवासिनः, क्षणं यावत् दृश्यमेकं कल्पयन्तु। कोलकातायां जान्युआरी समयः अस्ति। द्वितीय विश्वयुद्धं सजवं संचरति। अत्र च भारते आङ्ग्लीयान् विरुध्य रोषः चरमस्थितौ प्रवर्तते। अनेन कारणेन नगरे आरक्षिणां सघन नियोजनमस्ति। कोलकातायाः मध्यक्षेत्रे एकम् आवासं परितः आरक्षिबलानाम् उपस्थितिः सचेष्टा अस्ति। एतस्मिन् अन्तरे पिङ्गलवर्णीयं प्रावारकम् उरुकं कृष्णशिरस्त्रं च धारयन् एकः दीर्घपुरुषः रात्र्यन्धकारे कारयानेन बङ्गालयतः बहिरागच्छति। अनेकानि उच्चसुरक्षायुक्तानि निरीक्षणपिटकानि लङ्घयन् असौ गोमो इत्याख्यं रेलास्थानकं प्राप्नोति। इदं स्थानकमधुना झारखण्डे वर्तते। इतः असौ रेलयानेन अग्रे गच्छति। अनन्तरम् अफगानिस्तान मार्गेण असौ यूरोप महाद्वीपं गतवान्। एतच्च सर्वम् आङ्ग्लशासनस्य अभेद्य सुरक्षायां सत्यामपि समभवत्। सखायः, एषा कथा भवद्भ्यः चलच्चित्रदृश्यमिव भासते। भवन्तः चिन्तयन्तः स्युः यद् एतावत् साहसस्य प्रदर्शकः मानवः कया मृत्तिकया निर्मितः स्यात्। वस्तुतोऽयं जनः न कोऽपि अन्यः अपि तु अस्माकं देशस्य महान् वीरः नेताजी सुभाषचन्द्र बोसः एव आसीत्। जान्युआरी मासस्य 23तमे दिवसे एतस्य महापुरुषस्य जयन्ती पर्व वयमधुना पराक्रमदिवस नाम्ना आचरामः। तस्य शौर्यसम्बद्धायाम् अस्यां गाथायामपि वयं तस्य पराक्रमस्य आभासं कुर्मः। कतिपयवर्षपूर्वमहं तस्मिन्नेव गृहे गतवान् आसम्, यतः असौ आङ्ग्लीयान् वञ्चयित्वा पलायितः आसीत्। तस्य तत्कारयानम् अद्यापि तत्रैव अस्ति। तदनुभवः मम कृते अतीव विशेषः अवर्तत। सुभाषमहोदयः दूरदर्शी आसीत्। साहसं तु तस्य स्वभावे निहितमेव आसीत्। एतावदेव नैव, असौ अतिकुशलः प्रशासकः अप्यासीत्। केवलं 27 वर्षाणाम् अवस्थायाम् असौ कोलकाता निगमस्य मुख्य कार्यपालकाधिकारित्वेन नियुक्तः। अनन्तरं चासौ महापौरस्य उत्तरदायित्वमपि निभालितवान्। तेन प्रशासकत्वेनापि अनेकानि महत्कार्याणि सम्पादितानि। बालकानां कृते विद्यालयस्थापनं, निर्धनबालानां कृते दुग्धव्यवस्था, स्वच्छतायाश्च कृते तस्य प्रकल्पाः अद्यापि स्मर्यन्ते। नेताजी सुभाषवर्यस्य रेडियो इत्यनेन साकमपि गहन सम्बन्धः अवर्तत। असौ आजाद हिंद रेडियो इत्येतं स्थापितवान्, यस्मिन् जनाः तस्य वचांसि श्रोतुं सोत्साहं प्रतीक्षन्ते स्म। तस्य सम्बोधनैः वैदेशिकं शासनं विरुध्य युद्धाय नूतन बलं प्राप्यते स्म। आजाद हिंद रेडियो इत्यत्र आंग्ल, हिंदी, तमिल, बांग्ला, मराठी, पंजाबी, पश्तो, उर्दू भाषासु वार्ता प्रसारणं भवति स्म। अहं नेताजी सुभाष चंद्र बोस महोदयाय शिरसा नमामि। देशस्य यूनां कृते मम आह्वानमस्ति यत् ते अस्य महतः नेतुः विषये अधिकाधिकम् अध्ययनं कुर्वन्तु, तस्य च जीवनेन प्रेरणां गृह्णन्तु। सखायः, मन की बात कार्यक्रमः प्रतिवारं मां राष्ट्रस्य सामूहिक प्रयासैः भवतां च सर्वेषां सामूहिक इच्छाशक्त्या संयोजयति। प्रतिमासमहं भवतः प्रभूत संख्याकान् उपक्षेपान् विचारांश्च प्राप्नोमि। प्रत्येकं च वारम् एतान् विचारान् दृष्ट्वा विकसित भारतस्य संकल्पं प्रति मम विश्वासः अधिकतया वर्धते। भवन्तः एवमेव स्वीयकार्यैः भारतं सर्वश्रेष्ठं कर्तुं प्रयासान् सततम् आचरन्तु। क्रमेऽस्मिन् मन की बात इत्यत्र एतावदेव। अग्रिममासे वयं पुनः मेलिष्यामः। भारतीयानाम् उपलब्धीनां, संकल्पानां, सिद्धीनां च
नूतनाभिः गाथाभिः साकं बहुशो धन्यवादाः। नमस्कारः।